श्री गुरुभ्यो नमः हरिः ओम। श्रीमद् भागवतम कैंटो 5 द क्रिएटिव इंपेटस चैप्टर 16 द डिस्क्रिप्शन ऑफ जंबूद्वीप। राजोवाच उक्तस्त्वया भूमण्डलायाम विशेषो यावत् आदित्यस्तपति यत्र चासौ ज्योतिषां गणैश्चन्द्रमा वासः दृश्यते तत्रापि प्रियव्रतरतचरणपरिकातैः सप्तभिः सप्त सिन्धव उपक्लुप्ता यत एतस्य सप्तद्वीप विशेष विकल्पस्त्वया भगवन् खलु सूचित एतदेवाखिलम् अहं मानतो लक्षणतश्च सर्वं विजिज्ञासामि भगवतो गुणमये स्थूलरूप आवेशितं मनोह्यगुणेऽपि सूक्ष्मतम आत्मज्योतिषी परे ब्रह्मणि भगवति वासुदेवाज्ञे क्षमम् आवेशितुं तदुहैतद्गुरोर्हस्यनुवर्णयितुम् इति। ऋषिर्उवाच न वै महाराज भगवतो मायागुणविभूते काष्ठां मनसा वचसा वादिगन्तुम् अलं विबुदायुषापि पुरुषस्तस्मात्प्राधान्येनैव भूगोलकविशेषं नामरूपमानलक्षणतो व्याख्यास्यामः यो वायं द्वीपकुवलयकमलकोशाभ्यन्तर घोषो नियुतयोजनविशाल समवर्तुलो यता पुष्करपत्रम् यस्मिन् नववर्षाणि नवयोजनसहस्रायामान् यष्टभिर्मर्यादाघिरिभिः सुविभक्तानि भवन्ति येषां मध्ये इलावृतं नामाभ्यन्तरवर्षम् यस्य नाभ्याम् अवस्थित सर्वत सौवर्ण कुलगिरिराजो मेरुर्द्वीपायामः समुन्नाह कर्णिका भूत कुवलय कमलस्य मूर्धनी द्वात्रिंशत्सहस्रयोजन विततो मूले षोडशसहस्रं तावत् आन्तर्भूम्यां प्रविष्टः उत्तरोत्तरेणेलावृतं नीलश्वेतशृङ्गवान् इति त्रयो रम्यकहिरण्मयकुरूणां वर्षाणां मर्यादाघिरयप्राग् आयता उभयत क्षारोदावदयो द्विसहस्रपृतव एकैकश पूर्वस्मात् पूर्वस्मात् उत्तर उत्तरो दशांशादिकांशेन धैर्य एव ह्रसन्ति एवं दक्षिणेनेलावृतं निषधो हेमकूटो हिमालय इति प्रागायता यता नीलादयो युतयोजनोच्छेदा हरिवर्ष किं पुरुषभारतानां यता सङ्ख्यं ततैवेलावृतम् अपरेण पूर्वेण च माल्यवद् गन्धमादना वा नीलनिषदा यतौ द्विसहस्रम् पप्रततु केतुमालभद्राश्वयो सीमानं विददाते
मंदरो मेरुमंदर सुपार्श्वकुमुद इत्ययुत योजन विस्तारोन्नाह मेरोष चतुर्दिशम् अवष्टम् बगिरय उपक्लुप्ताः चतुर्श्वेतेषु चूत जम्बूकदम्बज्ञग्रोदाश्चत्वार पादपप्रभरा पर्वत केतव इवादी सहस्रयोजनोन्नाः स्थावद्विटप विततयशतयोजन परिणाः ह्रदाश्चत्वारपयो मद्दिक्षुरसमृष्टजला यदुपस्पर्शिन उपदेवगणा योगैश्वर्याणि स्वाभाविकानि भरतर्षभधारयन्ति देवोद्यानानि च भवन्ति चत्वारि नन्दनं चैत्ररतं वैप्राजकं सर्वतो भद्रम् इति येष्वमर परिवृडा सह सुरललना ललामयूतपतय उपदेवगणैरुपगीयमानमहिमान किल विहरन्ति मन्दरोत्सङ्ग एकादशशतयो जनोत्तुङ्गदेवचूतशिरसो गिरिशिखरस्थूलानि फलान्यमृतकल्पानि पतन्ति तेषां विशीर्यमाणानाम् अतिमधुरसुरभिसुगन्धि बहुलारुणरसोदेनारुणोदा नाम नदी मन्दरगिरी शिखरान् निपतन्ति पूर्वेणेलावृतम् उपप्लावयति यदुपजोषणाद् भवान् या अनुचरीणां पुण्यजन वधूनाम् अवयवस्पर्शसुगन्धवातो दशयोजनं समन्ताद् अनुवासयति एवं जम्बूफलानाम् अत्युच्चनिपातविशीर्णानाम् अनस्तिप्रायाणाम् इबकाय निभानाम् रसेन जम्बूनाम नदी मेरुमन्तरशिखरात् अयुतयोजनाद् अवनितले निपतन्ति दक्षिणेनात्मानं यावत् इलावृतम् उपस्यन्दयति तावत् उभयोरपि रोधसोर्या मृत्तिका तत्रसेनानुविद्यमाना वाय्वर्कसंयोगविपाकेन सदामरलोकाभरणं जाम्बूनदं नाम सुवर्णं भवति यदुहभावविबुधादयसह युवतिभिर्मुकुटकटककटिसूत्राद्याभरणरूपेण खलु धारयन्ति यस्तु महाकदम्बसुपार्श्वनिरूढो यास्तस्य कोटरेभ्यो विनिसृता पञ्चायामपरिणाः पञ्चमदुद्धारा सुपार्श्वशिखरात्पतन्त्यो परेणात्मानम् इलावृतम् अनुमोदयन्ति याह्युपयुञ्जानानां मुखनिर्वासितो वायु समन्ताच्चतयोजनम् अनुवासयति एवं कुमुदनिरूढो यशतवर्षो नाम वटस्तस्य स्कन्देभ्यो नीचीनापयो दधिमधुघृतगुडान्नाद्यम्बर शय्यासनाभरणादयः सर्व एव कामदुगानदा कुमुदाग्रात्पतन्तस्तम् उत्तरेणेलावृतम् उपयोजयन्ति यान् उपजुषाणानां न कदाचित् अपि प्रजानां
बलीपलितक्लमस्वेदधौर्गन्ध्यजरामय मृत्युशीतोष्णवैवर्ण्योपसर्गादयस्ताप विशेषा भवन्ति यावज्जीवं सुखं निरतिशयं येव कुरङ्गकुररकुसुम्बवैकन्कत्रिकूटशिशिरपतङ्ग रुचक निषद श्रीनिवास कपिल शङ्क वैदुर्य जारुदि हंस ऋषभ नाग कालञ्जर नारदादयो विंशति गिरयो मेरो कर्णिकाया इव केसर भूता मूल देशे परित उपक्लुप्ताः छटर देवकूटौ मेरुं पूर्वेणाष्टदश योजन सहस्रम् उदगायतौ द्विसहस्रम् पृथुतुण्डौ भवतः एवम् अपरेण पवनपारियात्रौ दक्षिणेन कैलास खरवीरौ प्राग् आयतावेवम् उत्तरतस्त्रिशृङ्ग मकरावष्टभिर्एतैः परिसृतोऽग्निरिव परितश्च कास्ति काञ्चन गिरिः मेरोर्मूर्धनि भगवत आत्मयोनिर्मद्यत उपक्लुप्तां पुरीं अयुतयोजनसाहस्रीं समचतुरस्रां शातकौम्भीं वदन्ती ताम् अनुपरितो लोकपालानाम् अष्टानां यता दिशं यता रूपं तुरीयमानेन पुरोष्टा उपक्लुप्ताः हरि ओम तत्सत्।